नमस्ते रुद्रमण्यव उतोत इषवे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुद नमः या त इषुः शिवतमाशिवम् बभूव ते धनुः शिवा शरव्या या नो रुद्रमृडया या ते रुद्रशिवा तनूरघोरापापकाशिनी पापकाशिनी नस्तनुवाशन्तमया गिरिशन्ताभि चाकशीः यामिषुम् गिरिशन्त हस्ते बिभर्ष्यस्तवे शिवाङ्गिरित्रताम् कुरु माहि पुरुषम् जगत् शिवे नव च सात्वा गिरिशाच्छा वदामसि यथा नः सर्वमि अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिषक् अहे कश्च सर्वा आञ्जम्भयन् सर्वाश्च यातु धान्यः असौ यस्ताम्रो अरुण उत बभ्रुः सु ये मागुम् रुद्रा अभितो दिक्ष श्रिता सहस्रशो वैशोगुम् असव्यो वसर्पति नीलग्रेवो विलोहितः उतैनं गोपा दृशन्नुदहार्यः दयनं विश्वा भूतानि सदृ ॐ नमः शिवाय ॐ नमः शिवाय शिवाय ॐ नमः शिवाय ॐ नमः शिवाय शिवाय ॐ नमः शिवाय ॐ नमः शिवाय

అభిలాసం జుహోతన యొక్క భువనాని జన్మ నక్షత్ర వశాత్తు నామ నక్షత్ర వశాత్తులున్నా ఈ నక్షత్ర హారతిని దర్శించడం వల్ల ఆయా దోష పరిహారములు జరుగు ఓం జై జగదీశ సాయి జై జగదీశ శశివ श्रीपरा सर्व स्वामी सर्व